श्रीमद्भागवते प्रथमस्कन्धे अथ एकोनविंशोऽध्यायः सूत उवाच महीपतिस्त्वत तत्कर्म गर्ह्यं विचिन्तयन्नात्मकृतं सुदुर्मनाः अहो मया नीचमनार्यवत्कृतं निरागसि ब्रह्मणि गूढतेजसी ध्रुवं ततो मे कृतदेवहेलनाद् दुरत्ययं व्यसनं नातिदीर्घात् तदस्तु कामं त्वघनिष्कृताय मे यथा न कुर्यां पुनरेव मद्धा अद्यैव राज्यं बलमृद्धकोशं प्रकोपितब्रह्मकुलानलो मे दहत्वभद्रस्य पुनर्न मे भूत् पापीयसी धीर्द्विजदेवगोभ्यः सचिन्तयन्नित्तमथा शृणोद्यथा मुने सुतोक्तो निरृतिस्तक्षकाख्यः स साधु मेनेन चिरेण तक्षकानलं प्रसक्तस्य विरक्तिकारणम् अथो विहाये मम मुञ्च लोकं विमर्शितौ हेयतया पुरस्तात् कृष्णाङ्घ्रिसेवामधिमन्यमानघ उपाविशत्प्रायममर्त्यनध्यां या वैलसच्छ्रीतुलसी विमिश्रकृष्णाङ्घ्रिरेण्वभ्यधिकाम्भुनेत्री पुनाति लोकानुभयत्र शेषान् कस्तां न सेवेतमरिष्यमाणः इति व्यवच्छिद्य स पाण्डवेयः प्रायोपवेशं प्रति विष्णुपद्यां दध्यौ मुकुन्दाङ्घ्रिमनन्यभावो मुनिव्रतो मुक्तसमस्तसङ्गः तत्रोपजग्मुर्भुवनं पुनाना महानुभावा मुनयः स शिष्याः प्रायेण तीर्थाभिगमापदेशैः स्वयं हि तीर्थानि पुनन्ति सन्तः अत्रिर्वसिष्ठश्च वनशरद्वान् अरिष्टनेमिर्भृगुरङ्गिराश्च पराशरोगादिसुधोतरामघ उतथ्य इन्द्रप्रमदेद्मवाहौ मेधातिथिर्देवल आष्टिषेणो भारद्वाजो गौतमपिप्पलादः मैत्रेय और्वकवशकुम्भयोनिः द्वैपायनो भगवान् नारदश्च अन्ये च देवर्षि ब्रह्मर्षिवर्याः राजर्षिवर्या अरुणादयश्च नानार्षेयप्रवरान् समेतान् अभ्यर्च्य राजा शिरसाववन्दे सुखोपविष्टेष्वततेषु भूयः कृतप्रणामश्वचिकीर्षितं यत् विज्ञापयामास विविक्तचेताः उपस्थितोऽग्रेऽभिगृहीतपाणिः राजोवाच अहो वयं धन्यतमानृपाणां महत्तमानुग्रहणीयशीलाः राज्ञां कुलं ब्राह्मणपादशौचाद् दूराद्विसृष्टं बत गर्ह्यकर्म तस्यैव मेघस्य परावरेषो व्यासत्तचित्तस्य गृहेष्वभीक्ष्णं निर्वेदमूलो द्विजशापरूपो यत्र प्रसक्तो भयमाशु धत्ते तं मोपयातं प्रतियन्तु विप्रा गङ्गा च देवी धृतचित्तमीशे द्विजोपसृष्टकुहकस्तक्षको वा दशत्वलं गायत विष्णुगाथाः पुनश्च भूयाद्भगवत्यनन्ते रतिप्रसङ्गश्च तदाश्रयेषु महत्सु यामुपयामि सृष्टिं मैत्रस्तु सर्वत्र नमो द्विजेभ्यः इति स्म राजाध्यवसाय युक्तः प्राचीनमूलेषु कुशेषु धीरः उदङ्मुखो दक्षिणकूल आस्ते समुद्रपत्या स्वसुतन्यस्तभारः एवं च तस्मिन् नरदेवदेवे प्रायोपविष्टे दिवि देवसङ्घाः
प्रशस्य भूमौ व्यकिरन् प्रसूनैः मुदा मुहुर्दुन्दुभयश्च नेदुः महर्षयो वै समुपागताये प्रशस्य साद्वित्यनुमोदमानाः ऊचु प्रजानुग्रहशीलसाराः यदुत्तमश्लोकगुणाभिरूपं न वा इदं राजर्षिवर्यचित्रं भवत्सु कृष्णं समनुव्रतेषु ये ध्यासनं राजकिरीटजुष्टं सद्यो जहुर्भगवत्पार्श्वकामाः सर्वे वयं तावदिहास्महेद्य कलेवरं यावदसौ विहाय लोकं परं विरजस्कं विशोकं यास्यत्ययं भागवत प्रधानः आश्रित्य तद्ऋषिगणवच परीक्षित समं मदुच्युद्गुरुचाव्यलीकम् आभाषतैनानभिनन्द्य युक्तान् शुश्रूषमाणश्चरितानि विष्णोः समागता सर्वत एव सर्वे वेदा यथा मूर्तिधरा स्त्रिपृष्ठे नेहाथ वा मुत्र च कश्चनार्थ ऋते परानुग्रहमात्मशीलम् ततश्च वपृच्छमिमं विपृच्छे विश्रभ्य विप्रा इति कृत्यतायां सर्वात्मना म्रियमाणैश्च कृत्यं शुद्धं च तत्रामृषताभियुक्ताः तत्राभवद्भगवान् व्यासपुत्रो यदृच्छया गामटमानो नपेक्षक अलक्ष्यलिङ्गो निजलाभतुष्टो ऋतश्च बालैरवधूतवेशक तं द्व्यष्टवर्षं सुकुमारपादकरोरुबाह्वं सकपोलगात्रं चार्वायताक्षोन्न सतुल्यकर्णः सुभ्राननं कम्बुसुजातकण्ठं निगूढजत्रुं मृदुतुङ्गवक्षसम् आवर्तनाबिम्बलिवल्गूदरं च दिगंबरं वक्त्रविकीर्णकेशं प्रलम्बबाहुं स्वमरोत्तमाभं श्यामं सदा पीच्यवयोऽङ्गलक्ष्म्या स्त्रीणां मनोज्ञं रुचिरस्मितेन प्रत्युत्थितास्ते मुनयस्वासनेभ्यः तल्लक्षणज्ञा अपि गूढवर्चसं स विष्णुरातोतिथय आगताय तस्मै सपर्यां शिरसा जहार ततो निवृत्ता ह्यबुधा स्त्रियोर्भकाः महासने सोपविवेशपूजितः ससंवृतस्तत्र महान् महीयसां ब्रह्मर्षिराजर्षिदेवर्षिसङ्घैः व्यरोचतालं भगवान् यथेन्दुः ग्रहक्षतारानिकरैपरीतः प्रशान्तमासीनमकुण्ठमेधसं मुनिं नृपो भागवतोऽभ्युपेत्य प्रणम्य मूर्धावहितकृताञ्जलिः नत्वा गिरासूनृतयान्वपृच्छत् परीक्षिदुवाच अहो अद्य वयं ब्रह्मन् सत्सेव्याक्षत्रबन्धवः कृपयातिथिरूपेण भवद्भिस्तीर्थकाकृताः येषां संस्मरणात् पुंसां सद्यः शुध्यन्ति वै गृहाः किं पुनर्दर्शनस्पर्शपादशौचासनादिभिः सान्निध्याते महायोगिन् पातकानि महान्त्यपि सद्यो नश्यन्ति वै पुंसां विष्णोरिव सुरेतराः अपि मे भगवान् प्रीतः कृष्णः पाण्डुसुतप्रियः पैतृष्वसेयप्रीत्यर्थं तद्गोत्रस्यात्तबान्धवः अन्यथा ते व्यक्तगतेः दर्शनं न कथं नृणां नितरां म्रियमाणानां संसिद्धस्य वनीयसः अत पृच्छामि संसिद्धिं योगिनां परमं गुरुं पुरुषस्येह यत्कार्यं म्रियमाणस्य सर्वथा यच्छ्रोतव्यमथो जप्यं
यत्कर्तव्यं ऋभि प्रभो स्मर्तव्यं भजनीयं वा ब्रूहि यद्वा विपर्ययम् नूनं भगवतो ब्रह्मन् गृहेषु गृहमेधिनां न लक्ष्यते ह्यवस्थानम् अपि गोदोहनं क्वचित् सूत उवाच एवमाभाषितपृष्ठः स राज्ञाश्लक्ष्णया गिरा प्रत्यभाषत धर्मज्ञो भगवान् बादरायणिः इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां प्रथमस्कन्धे शुकागमनं नाम एकोनविंशोऽध्यायः।